सुप्रीम कोर्ट जज ఇప్పుడే వచ్చాను బాబు లోపల లైబ్రరీ దగ్గర ఉన్నాను ज्ञान संग्रह संपादितः तस्यापि सान्द्रध्वनिमुद्रणायाः लोकार्पणं भविष्यति। अनन्तरम् अतिथीनां सम्माननं कुलाधिपतीनां दीक्षान्तसमारोहस्य समापनाय राष्ट्रगानम् एते कार्यक्रमः प्रायः होराद्वयात्मकः अयं कालः। ये बालकाः सन्ति अथवा शिशवः भवन्ति तेषां सुरक्षितया भवन्तः रक्षणं कुर्वन्तु। तेषां कोशः मांस इति सविनम्रं निवेदनं भवति। अयं कार्यक्रमः द्वितीयः द्विहोरात्मकः कार्यक्रमः भवति। अयम् अत्यन्तम् अतीव पवित्रः कार्यक्रमो भवति। समावर्तनसंस्कारः इति उच्यते। अतः दीक्षान्तसमारोहेऽस्मिन् भवन्तः सर्वेपि आगच्छन्तु। पुनः निवेदनं क्रियते छात्राः विद्यावान् एम्पल् स्टूडेण्ट्स् केचन स्वर्णपदकभाजः आचार्य सर्वप्रथमं विद्यावारिधि प्रस्थापनं भवति। देशे च विद्यावारिधिस्नातकाः उत्तिष्ठन्तु इति कथनसमनन्तरं सर्वे उत्थिताः भवेयुः। तदनन्तरं ते कुलाधिपतिम् उद्बोधयन्ति, अनुमोदन्ति। अहं भवतां समक्षं विद्यावारिधिस्नातकान् उपस्थापयामि। एतैः यथाविधि आगम धर्मशास्त्र पुराणेतिहास अद्वैतवेदान्त विशिष्टाद्वैतवेदान्त व्याकरण शिक्षाशास्त्र साहित्य शास्त्रबोध मीमांसा दर्शनेषु विभिन्नानाम् आचार्याणां मार्गदर्शने शोधकार्यं निर्वर्त्य शोधप्रबन्धांश्च उपस्थाप्य परीक्षाद्वारा स्वीय विद्यावारिधि त्रिपाठी योग्यता संपादिता। प्रार्थये विद्यावारिधि उपाधि प्रदानेन एतां सभाजयन्तु अत्र भवन्तः इति एतावत्पर्यन्तं ते कुलाधिपतिम् अनुनन्दन्ति। तावत्पर्यन्तं विद्यावारिधि छात्राः उत्थिता एव भवेयुः। तदनन्तरं कुलाधिपतयः कथयिष्यन्ति। अहं जगतस्य राष्ट्रीय संस्कृत विद्यापीठस्य कुलाधिपतित्वेन विद्यावारिधि त्रिपाठी इति उपाधेः भवतः अनुमन्ये अनुन्धे च भवन्तः आजीवनं अस्य उपाधेः योग्यतां संवर्धयेयुः इति
तावत्पर्यन्तं विद्यावारिधि छात्राः तत्रैव उत्थिताः भूत्वा क्रमशः नामानि पठ्यन्ते ते आगत्य यथाक्रमम् उपविष्टा भवेयुः इति अस्माकं विनम्र निवेदनं भवति। यतः कार्यक्रमः अतीव समय अनुकूलः भवेत्, अतः ते छात्राः यथा नाम उच्चारणं क्रियते तथैव उपविशन्तु। ये केचन छात्राः नागताः तेषां कृते स्थानानि तत्रैव समुपस्थापयन्तु। ఆదికియనాది హరినామం శోధించిరిదియే సురలును ఆది समारोहे सर्वेषां स्वागतं व्याहरामः। ये गणमान्याः विशिष्टातिथयः न्यायमूर्तयः मुकुन्दकामशर्ममहाभागाः अस्माकं मान्यमान्याः महामहिमसारिणः श्रीमन्तमहाभागात् जानकीवल्लभट्टनायकमहाभागाः अस्माकं सङ्घायप्रमुखाः सर्वेषां स्वागतं व्याहरामः। ते वेदिकां विभूषयिष्यन्ति।
वैदिकी प्रार्थनाया अधुना षोडश दीक्षांत समारोहः आरप्स्यते वैदिक पंडितान् अहम् अनुनन्दे स्वस्तिवाचनाय. Let us begin our function through a Vedic prayer chanted by the Vedic Pandits. Om Pranadevi Saraswati Vade Bharvadine Vade Yela Vitriya Vado Ahadiva Prahatah Parvatana Saraswati Vijata Gandu Yajnam Bhavan Devi Dushana Bhutati Shakman Navajam Sati Shunadu Suganta Sugam Suganta Me Sugam Suganta Me Sugamyate Sugam Jame Tatame Shayanagam Shayanam Me Tatame Shayanam Me Shayanagam Shayanam Me Shayananta Shayanam Me Shayananja Shayananja Shayanagam Shayananta Me Shayanagam Shayananta Me Jame Tatame Susha Susha Me Tatame Susha Me Susha Susha Me Susha Jada Susha Me Susha Ja Susha Jada Susha Susha Ja Me Susha Susha Ja Me Susha Ke Susha Jame Jame Sudinam Sudinam Me Jame Sudinam Me Sudinam Sudinam Me Sudinam Jada Sudinam Me Sudinam Ja Sudinam Jada Sudinam Sudinam Ja Me Sudinam Sudinam Ja Me Sudinam Iti Sudinam Ja Me Jame Mayiti Me Nayam Bhagavantasya Ma Tanpa Bhagasarvaityo Havime Sana Bhagapura Eta Bhaveha Samadvara Yoshasa Namanta Yadikrave Vasudaya Paraya Arvadinam Vasubhidam Bhagannaha Rathamivaashvavadina Avahantu Ashvavade Tvavadena Ushasaha Veeravade Stadavachandu Bhadraha Vrudandavana Vishwara Pravina Yoyam Parasvasti Visradanaha तदनु परम्परानुसारम् अस्माकं विद्यापीठस्य कुलगीतं गीयते अस्माकं विद्यापीठछात्रैः इदं च कुलगीतम् अस्माकं मान्यैः कुलपतिभिः विरचितं वर्तते तस्यापि आनन्दं वयम् अनुभवामः. The Vidyapita students will now sing the Kula Geetam, which has been composed by our Honorable Vice Chancellor.
संस्कृत विद्यापीठम राष्ट्रीय संस्कृत विद्यापीठम राष्ट्रीय संस्कृत विद्यापीठम। अस्य राष्ट्रीय संस्कृत विद्यापीठस्य कुलाधिपतयः अनुरुध्यन्ते ते षोडश दीक्षांत समारोहस्य आरंभस्य उद्घोषणं विदधतु इति। I request Honorable Chancellor of the Vidyapita and Governor of Assam, Dr. J.B. Patnaik ji, to declare the convocation open. तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन षोडश दीक्षांत समारोहस्य आरम्भम् उद्घोषयामि। अहम् अनुरुन्धे तत्र भवतः अस्माकं मान्यानां कुलपतीन् आचार्यान् हरेकृष्ण सतपथि महाभागान् आगन्तॄणां सम्मानोपाधिभाजः अधुना उपाधिधारिणः ये सन्ति तेषां स्वागतं विधातुम्। I request our Honorable Vice Chancellor, Professor Hare Krishna Satapathy ji, to welcome the gathering. ॐ अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। परम सम्माननीयः षोडश दीक्षान्त समारोहस्य अध्यक्षः महामहिमशालिनः महामान्याः कुलाधिपतयः तथा महामान्य राज्यपालाः प्रज्ञानवाचस्पति डॉक्टर जानकी वल्लभ पट्टनायक महोदयाः, महामान्य श्रीमती राज्यपाल श्रीमती जयंती पट्टनायक महोदयाः, अस्य समावर्तन समारोहस्य मुख्यातिथयः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य मान्यवर कुलाधिपतयः न्यायमूर्तयः डॉक्टर मुकुंद काम शर्मा महोदयाः, श्रीमती शर्मा महोदयाः, अवसरेस्मिन् महामहोपाध्याय उपाधिभाजः डॉक्टर समुद्रलाल लक्ष्मणया, डॉक्टर अशोक कुमार चाटर्जी महोदयाः, वाचस्पति दिलीप उपाधिभाजः डॉक्टर मनुभाई पटेल, श्री एम.बी. सिंहाचल शास्त्री महोदयाः, प्रबंधक परिषदः विद्वत् परिषदः तथा अन्यासां विश्वविद्यालय समितीनां मान्याः सदस्याः, विभिन्न संकाय प्रमुखाः, विभागीय मुख्याः तथा आचार्याः, कुलसचिव समेताः विश्वविद्यालयस्य अस्य सर्वे पदाधिकारिणः कर्मचारिणः प्रिय स्नातकाः सांवादिकाः निमन्त्रिताः अतिथयः अत्यन्तम् आदरणीयाः स्नेहभाजनानि छात्राः छात्राश्च। अद्य अस्माकं परमं सौभाग्यं यत् श्री श्री स्वामी वेंकटेश्वर पदारविन्द पवित्रीकृतेस्मिन् तिरुपति क्षेत्रे विराजमाने अत्र ज्ञान मंदिरे अस्माभिः षोडश दीक्षान्त समारोहः परिपाल्यते। अस्मिन् मंगलमय माहेन्द्र मुहूर्ते शुभावसरे अत्र उपस्थितानां तत्र भवतां सर्वेषां विद्यापीठस्य सर्वांगीण विकासाय दत्तप्राणानां संकल्पबद्धानां आचार्याणां पदाधिकारिणां कर्मचारिणां स्नातकानां निमंत्रितानां अतिथीनां तथा विद्यार्थिनीनां च कृते विद्यापीठपक्षतः स्वागतं सुस्वागतं अभिनंदनं शुभाभिनंदनं च विनिवेदयामि। प्रस्फुटितैः पुष्पैः यथा उपवनं विभ्राजते आकर्षणीयैः पल्लवैः यथा कल्पद्रुमः विराजते समुज्ज्वलैः नक्षत्रैः यथा महाकाशः विद्योतते तथा भवादृशैः सुरभारती चरण पंकज चंचरिकैः
काव्यशास्त्र रसिकैः विद्वद्भिः अतिथिवर्जैः समावर्तन सभा प्राङ्गणमिदं नितरां संशोभते। महामहिमशालिनां कुलाधिपतिनां महामान्य राज्यपाल प्रज्ञान वाचस्पति डॉक्टर जानकी वल्लभ पट्टनायक महोदयानाम् आध्यक्षे अनुष्ठितेऽस्मिन् दीक्षान्त समारोहे अस्माकं मान्य मुख्य अतिथीनां न्यायमूर्ति डॉक्टर मुकुन्दकाम शर्मणाम् उपस्थितिः अस्माकं सर्वेषां कृते यथा प्रेरणादायिनी तथा आनन्दप्रदायिनी। हे माननीयाः, न केवलं श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य महामान्य कुलाधिपति रूपेण अपितु संपूर्ण संस्कृत वाङ्मयस्य अद्वितीय पृष्ठपोषक रूपेण संस्कृतस्य भारतीय संस्कृतेश्च विकासाय तत्र भवतां मार्गदर्शनम् अविस्मरणीयम्। अस्माकं सौभाग्यं यत् एतत् महनीय कार्य सम्पादनार्थं यथा भगवत्या पद्मावत्या सह शङ्खपाणिः मुकुन्दः जगत्पालनं करोति तथा ब्राह्मीतु भारती भाषा गिर्वाकवाणी सरस्वती इति उक्तति सा सुरसरस्वती स्वरूपिण्या मारां भारती शर्मा महोदयया सह निरन्तरं मेधमानः भवान् संस्कृत संसारस्य पालनं विदधाति। अवसरेऽस्मिन् अत्र विराजमानयोः उभयोः तत्र भवतु पार्वती परमेश्वर कल्पयोः कृतज्ञता विनिवेदन पूर्वकम् अभिनन्दनं शुभाभिनन्दनं च कुर्मः। हे पूज्य न्यायमूर्ते जगति भगवती भारती भाग्यभानो भाषायाः वर्धनार्थं प्रमुदित मनसा चेष्टमान प्रकामम् अस्मिन् दीक्षान्तकार्ये वयं य भवतां योगदानेन धन्या। अस्मिन् दीक्षान्तकार्ये वयं य भवतां योगदानेन धन्या। सश्रद्धं सप्रमोदं सहृदय भवतां स्वागतं व्याहरामः। सुहृदः, अस्माकं विश्वविद्यालयस्य कृते जे महान्तः कल्पद्रुमाः येषां छत्रछायायां वयं सर्वे संवर्धिताः संरक्षिताः ते भवन्ति अस्माकं महामान्याः कुलाधिपतयः प्रज्ञानवाचस्पति डॉक्टर जानकी वल्लभ पट्टनायक महोदयाः। तेपि अत्र श्रीमती राज्यपाल माननीय जयंती पट्टनायक महोदयाभिः सह विराजन्ते। श्रीयुक्त पट्टनायक महोदयाः न केवलं लोकप्रियाः जननायकाः वा सुप्रसिद्धाः राष्ट्रनीतिज्ञाः अपितु शिक्षा साहित्य संस्कृत संस्कृति क्षेत्रेषु विश्वविश्रुताः विद्वांसः। हे मान्याः, विश्व प्रसिद्ध विद्यानगरी वाराणसी भवतां विद्या साधना क्षेत्रम्, आकुमारी हिमाचलं संपूर्णं भारतवर्षं भवतां कार्यक्षेत्रम्, महाभारतीय चेतना जोगात् समग्र वसुधैव भवतां कुटुम्बकम्। बनारस हिंदू विश्वविद्यालयस्य प्राक्तन छात्र रूपेण भवद्भिः जा मर्यादाजनकः मदन मोहन मालव्य स्मृति पुरस्कारः विगत वर्षे प्राप्तः तदस्माकं गौरवाय प्रकल्पते। मान्याः सुहृदः, एतदेव अत्र अहं भवतां सर्वेषाम् अवगतये कथयितुमिच्छामि यत् साहित्य जगतः जः अतीव मर्यादाजनकः साहित्य भारती इति पुरस्कारः अस्ति, तेन पुरस्कारेण ऐषमः दिनत्रयानन्तरम् आगामिनि नवमदिनाङ्के अस्माकं प्रियतमाः कुलाधिपतयः श्रीयुक्त पट्टनायक महोदयाः विभूषिताः भविष्यन्ति। एतत् अस्माकं विद्यापीठस्य गौरवमेव। तदर्थं भवतां सर्वेषां पक्षतः अस्माकं कुलाधिपतीनां कृते वयम् अभिनन्दनानि विनिवेदयामः। हे मान्याः कुलाधिपतयः, साहित्य संस्कृति संस्कृत समुन्नति क्षेत्रे भवताम् अमृतवर्षणि लेखनी निरन्तरतया चिरजागृता विद्यते। भवादृशान् संस्कृत संस्कृति संरक्षण निपुणान् विशिष्टान् विदुषः कुलाधिपति रूपेण सम्प्राप्य वयं धन्याः। विद्यापीठमिदं धन्यं, संस्कृत समग्र संस्कृत वाङ्मयं धन्यं। विश्वविद्यालयस्य अस्य जा सुमहती प्रगतिः भवति सा केवलं भवतां मार्गदर्शनेन शुभाशीर्वादेन च सम्भवति। पुनरेकवारं कृतज्ञता विनिवेदन पुरस्सरं
वयं तत्र भवतां स्वागतं सुस्वागतं च कुर्मः। हे पूज्यः जननायका जनमनो मंगल्य संवर्धकः भाषा संस्कृति संस्कृत प्रिय कला साहित्य संरक्षकः हे वाचस्पतयः स्वयं धिषणया हे जानकी वल्लभः हे दीक्षा विरतः कुलाधिपतयः सुस्वागतं स्वागतम्। सुहृदः अस्मिन् दीक्षान्त समारोहे जे चत्वारः विद्वांसः सम्मानजनक डॉक्टरेट उपाधिना विभूषिताः भवन्ति ते भारतवर्षस्य चतुर्धाम स्वरूपः मानवजातेः चतुर्वेदकल्पः तथा अखिल ज्ञान जगतः चतुस्तंभ स्वरूपः डॉक्टर समुद्रालाल लक्ष्मणया, डॉक्टर अशोक कुमार चटर्जी, डॉक्टर मनुभाई पटेल, श्री SMV सिंहाचल शास्त्रिणः भवन्ति। एतेषां सर्वेषां चतुर्णां विदुषां स्वस्वक्षेत्रेषु यत् नैपुण्यं यत् नैपुण्यम् अस्ति तेन समग्रं संस्कृत वाङ्मयं सुसमृद्धं भवति अभवत् भविष्यति च। यदा समुद्रलाल लक्ष्मणया महोदयः संस्कृत साहित्य व्याकरण दर्शनादिषु शास्त्रेषु कृतभूरि परिश्रमः तदा भारतीय दर्शन परम्परायां महान्तः यशस्विनः गुरवः भवन्ति डॉक्टर अशोक कुमार चटर्जी महोदयः। तथैव संपूर्ण मानव जातेः कल्याणाय प्रतिश्रुतिबद्धस्य लोकसेवक मंडलस्य स्थायिनः अध्यक्षः तथा भारतवर्षस्य सांस्कृतिक दूतरूपेण परिगणिताः विशिष्टाः समाजसेविनः विद्वांसः डॉक्टर मनुभाई पटेल महोदयाः अद्य सम्मानजनक डॉक्टरेट उपाधिना अलंकृताः भवन्ति। एवमेव हरेर्नामेव केवलम् कलौ नास्त्यैव गतिरन्यथा इति उक्त दिशा निरन्तरं हरिकथा उपस्थापने धुरन्धराः गुणिगणाग्रगण्याः श्रीयुक्त MV सिंहाचल शास्त्रीपादाः एतेभ्यः सर्वेभ्यः संवर्धनीयेभ्यः विद्वद्वरेभ्यः अहं विश्वविद्यालय पक्षतः अभिनन्दनं व्याहरामि। अन्ये च ये निमन्त्रिताः अतिथयः प्रबंध परिषदः विद्वत् परिषदः सदस्याः आचार्याः कर्मचारिणः वार्ताहराः तथा प्रियतमाः स्नातकाः गवेषकाः स्वर्णपदक विजेतारः छात्राश्च अत्र उपस्थिताः तेभ्यः सर्वेभ्यः स्वागतं सुस्वागतं सानन्दं सादरं शान्तरं च विनिवेदयामि। Friends, by congratulating all the esteemed invitees and graduates on the occasion of this 16th convocation, I deem it my proud privilege to present a brief account of the teaching, learning, research and extension activities of our university. This is the most sacred occasion on which we can also fine-tune our future plans to take this institution to the greater heights. Rashtriya Sanskrit Vidyapita, a university under Section 3 of UGC Act 1956, committed to the cause of promotion and propagation of Sanskrit and Indian culture, has been striving hard to attain excellence in each and every field of its curricular as well as extracurricular activities for the past 5 decades. The Vidyapita is presently imparting education in 21 departments, mainly pertaining to ancient Indian knowledge system related to Sahitya, Vyakarana, Jyotisha, Dharmasastra, Nyaya, Advaita Vedanta, Visishta Advaita Vedanta, Dvaita Vedanta, Agama, Mimamsa, Sankhya Yoga, Purana Itihasa, Education and Veda Bhashyam. Apart from these subjects, the Vidyapita also imparts teaching in modern subjects like computer science, history, mathematics, English, Telugu, Hindi, physical education, etc. The Vidyapita has got the distinction of having 4 innovative courses, that is, in comparative aesthetics in global perspective, in Sabdabodha and linguistic system, yoga therapy and stress management, ancient Indian management techniques, and 3 special assistance programs in Sahitya, education and darsanas, for which the institution has been receiving extra financial support from the UGC. In order to broaden the employment avenues of the pass outs of this Vidyapita,
the university has been implementing so many career-oriented certificate and diploma courses on Yoga Vijnana, NLP, web technology, temple culture, Paurahitya, Jyotisha, DTP in Indian languages, Purana Pravachanam, Vastu Shastra, e-learning, etc. So many major research projects, that is a critical edition of commentaries of Prakash Varsha and Janaraj on Kirata Arjunya of Bharavi, electronic text of Astadhyayi of Panini with the Kasika, Mahabhasya with hyperlinks, Dvaita Vedanta Vishwakosha, Sanskrit moral literature and its relevance, Banjara folk literature and culture in Hindi, preparing a critical edition of e-text of Tattva Chintamani with its commentary by Aloka and Jayadeva, extraction of multi-word expression of Sanskrit, critical edition of Upanishad, Raga Kavyas, written in imitation of Gita Govinda, documentation of Sanskrit journals in India, human values in Potanaj, Srimad Andhra Bhagavatam, and minor projects, that is preparation of reading cards in English for Sanskrit learners, motifs of myth, Puranas and folklore in Indian fiction in English, some quality assurance aspects of web designing with specific reference to university website in India are being implemented under successful guidance of the learned professors of this institution, and most of them have been completed. Apart from these major and minor research projects, this institution has got the distinction of implementing other important projects like Sanskrit Science Exhibition, Alphabet Gallery, Ramayana Project, Mahabharata Project, Multilingual Etymological Dictionary Project, and other academic programs under which a lot of activities are taken up with the assistance of both teaching and non-teaching staff with a view to ensure the further academic development of this university. Because of its unique academic attainments, research activities, and other extension programs, Rashtriya Sanskrit Vidyapita has been recognized by the University Grants Commission as the center of excellence in the subject of traditional Shastras, and I would humbly mention that this is the only Sanskrit university in the entire country that has got this unique distinction of being a center of excellence in the field of ancient Indian wisdom. Under this program, the university has been successfully executing 12 projects, that is Shastra Bharati course, publications, audio and video documentation, audio video recording center activities, Lipi Vikasa Pradarshini, electronic tools and ancient script learning, Sanskrit self-learning kits, documentation of artifacts, digitalization of manuscripts, yoga stress management and healing center, seminars, workshops, postgraduate courses to bridge computer science and Sanskrit language technology. I would like to bring to your kind notice that the foundation stone of this university was laid in the year 1961 by none other than the then Vice President and former President of India, a great exponent of moral education of the world, Dr. Sarvapalli Radhakrishnan. And at present, the university is celebrating its golden jubilee year, during which a lot of development activities have been undertaken, and most of them have been completed successfully. It is pertinent to mention that to mark the completion of 50 years of its successful existence, the institution has brought out 50 prestigious books authored by eminent scholars in a record time of 1 year. The Vidyapita has so far published 270 titles covering different Shastras, Vedas, further grow from strength to strength with the good wishes of all our friends, philosophers and guides. And may Lord Venkateswar Swami bless all of us. Jayatu Jayatu Nityam Bharatam Sarvabhaumam Jayatu Jayatu Tasya Bharati Sanskrutakya Jayatu Jayatu Vidya Pithametat Prasiddham Parayatu Cha Samesam Mangalam Venkatesah. बारंबारं सर्वेभ्यः उपस्थितेभ्यः अतिथिभ्यः सानन्दं नमोवाकं सादरं स्वागतं च विनिवेद्य अस्माकं विश्वविद्यालयस्य सर्वेषाम् आचार्याणां
अधिकारिणां कर्मचारिणां विशेषतः मम पुत्र कन्या कल्पानां विद्यार्थिनीनां सर्वविधं कल्याणं भगवतः कलिजुग प्रत्यक्ष दैवतस्य श्री श्री वेंकटेश्वर स्वामिनः परम पावन चरण कमल तले संप्रार्थ्य विरमामि विस्तरात्। धन्यवादाः। नमस्कारः। वाक्पुष्पैः स्वागत करणानन्तरम् अहम् अनुरुन्धे तत्र भवतः कुलपति महोदयान् अद्य अस्य षोडश दीक्षान्त समारोहस्य अध्यक्षाणां जानकी वल्लभ पट्टनायक महोदयानाम् एवञ्च अत्र विशिष्टातिथीनां मुकुन्दकामशर्मा महाभागानां च पुष्पगुच्छ प्रदानेन स्वागतं विधातुम् I request our revered Vice Chancellor Professor Hare Krishna Satapathy ji to welcome our revered Chief Guest Dr. Mukundakam Sharma and our Chancellor Dr. J.B. Patnaik by offering them bouquets. Let us all greet them and welcome them into our midst. Sir, we are happy to be with us. The Vidyapita feels proud and privileged to have you with us. वयम् आनन्दिताः तत्र भवतां समागमनेन अस्माकम् उपरि अनुग्रहेण च अधुना सम्मानोपाधिप्रदानाय गिरिशां परिचयपूर्वकं नाम्नाम् उपस्थापनं भविष्यति। सर्वप्रथमं महामहोपाध्याय प्रदानाय डॉक्टर समुद्रा लक्ष्मण महाभागानां परिचय प्रदानाय च आचार्यान् अस्माकं साहित्य संस्कृति संकाय प्रमुखान् एस सुदर्शन शर्मा महाभागान् अहम् अनुरुन्धे परिचय प्रदानाय समुद्रा लक्ष्मण महाभागान् उपस्थापयितुम्। Now is the time for the great moment of presenting the scholars who are to receive the honoris causa titles. First, the Professor Samudrala Lakshmanaya will be felicitated and conferred upon the title of Mahopadhyaya. This will be done by our Professor Dr. Sudarshan Sharma ji, Dean Faculty of Sahitya and Sanskriti. महामहिमशालिनः कुलाधिपति महोदयाः, अहं तत्र भवतां समक्षं राष्ट्रीय संस्कृत विद्यापीठस्य मानित विश्वविद्यालयस्य अस्य महामहोपाध्याय इति सम्मानोपाधिना विभूषयितुं साहित्य वेदान्तादिशास्त्रेषु कृतभूरि परिश्रमान् आचार्यान् समुद्राल लक्ष्मणय्य महाभागान् समुपस्थापयामि। आचार्याः समुद्राल लक्ष्मणय्य महाभागाः आन्ध्रदेशे उपश्री कालहस्ति येर्पेडु मण्डले काप्रकायलगुंट नामके ग्रामे 1949 वर्षे जनिमलभन्त। प्राथमिक विद्या समाप्त्यनन्तरं श्री वेंकटेश्वर विश्वविद्यालयात् साहित्य शिरोमणि उपाधिं स्नातकोत्तरोपाधिं च लब्ध्वा आंध्र प्रदेश सर्वकार संचालित पंडित प्रशिक्षणं प्रथमश्रेण्याम् उत्तीर्णाः। तदनु श्री वेंकटेश्वर प्राच्य कलाशालायां साहित्योपन्यासकपदम् अध्यक्षपदं च विभूष्य तिरुमल तिरुपति देवस्थानानां धर्म प्रचार परिषदः साचिव्यं सार्ध 7 वर्षाणि यावत् निर्वहन्। धर्म प्रचारे पुराण प्रबोध परीक्षां सञ्चालयन्तः भागवत परियोजनायाः विशिष्टाधिकारी पदं 5 वर्षाणि निरुह्य साम्प्रतं पुराणेतिहास परियोजनायां विशिष्टाधिकारी पदम् अलङ्कुर्वन्ति। अस्मिन्नेव पदे स्थित्वा श्रीमद्भागवतस्य व्याख्या चतुष्टय समन्वितस्य 11 सञ्चिकाः प्राकाशयन्। व्याख्याद्वयोवेतस्य श्रीमद्वाल्मीकि रामायणस्य 7 काण्डानां सम्पादनं कृत्वा काण्डचतुष्टयं प्राकाश्यमनयन्। अधुना 18 पुराणानाम् आन्ध्रानुवादं सम्पादयन्तः इमे मलयाळ सद्गुरु ग्रन्थावलीं, अमरवाणीं, मलयाळ सद्गुरु शतकं, मलयाळ सद्गुरु स्तुतिं, श्री प्रसन्न वंदमांबा प्रशस्तिं, मलयाळ स्वामिनः
विद्या प्रकाशानंद स्वामिनः कारुण्यानंद स्वामिनश्च जीवनचरितानि व्यलिखन्। एतदतिरिक्ताः सावित्री, मदालसा, नामदेव, हिंदू धर्म परिचय, कल्याण संस्कृति, श्री वेंकटेश्वर स्वामी अवतार नामकाः ग्रंथाः श्रीमद्भिः विरचिताः प्रकाशिताश्च। वेदांत धेरी, सद्गुरुवाणी, यात्रा भारती, सद्गुरु भारती नामिकानां पत्रिकाणां संपादकाः इमे योग वासिष्ठं, भर्तृहरि नीति शतकत्रयं, वैराग्यशतकं, रघुवंशं संस्कृतात् आंध्र भाषायाम् अन्ववदन्। श्रीमद्भागवत द्वितीय स्कंधं, महाभारत शांति पर्व च व्याख्यान्तः इमे अन्नमाचार्य संकीर्तनामृतम्, उपदेशामृतं, वीर क्षेत्र महात्म्यं च स्वतंत्रतया विरचयन्। सनातन वेदांत जनसभायाः अध्यक्षं, सद्गुरु सेवा समाजस्य साचिव्यं च निर्वहन्तः इमे भाग्यनगर संस्कृत भाषा प्रचारिणी सभायाः स्वर्णपदकं, राष्ट्रीय संस्कृत विद्यापीठस्य च प्रशस्तिपत्रं, वाचस्पति पुरस्कारं च, कोट्टि श्रीरामुलु तेलुगु विश्वविद्यालयस्य उत्तम पंडित पुरस्कारं, हिंदी भाषा प्रचार समितेः तेलुगु साहिती पुरस्कारं, मानभूषि अनंतशयनं अयंगार संस्थायाः उत्तम नागरिक बिरुदानि इत्यादीन् प्राप्य इमे संस्कृत आंध्र साहिती नभोमण्डले सूर्यायमानाः सन्तो विलसन्ति। मान्याः कुलाधिपतयः, अहं सम्प्रार्थये साहिती सार्वभौमान् आचार्यान् समुद्राल लक्ष्मणय्य महाभागान् तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य मानद विश्वविद्यालयस्य महामहोपाध्याय इति उपाधिना सभाजयन्तु तत्र भवन्तो भवन्त इति। अहं तिरुपति राष्ट्रीय संस्कृत विद्यालयस्य कुलाधिपतित्वेन आचार्यान् समुद्राल लक्ष्मणाय महोदयान् महामहोपाध्याय इति उपाधिना विभूषयामि। धन्यवादः। अधुना डॉक्टर अशोक कुमार चट्टोपाध्याय महोदयानां महामहोपाध्याय उपाध्ययमानाय आचार्यान् राधाकान्त ठाकुर महोदयान् अहम् अनुरोधे तेषां परिचयपूर्वकम् उपस्थापनं कर्तुम्। Now I invite Professor Radhakant Thakur ji, Dean Academic Affairs, to present before the audience Dr. Ashok Kumar Chatterjee for the presentation conferment of Mahamahopadhyaya title. महामहिमशालिनः कुलाधिपति महोदयाः, अहं तत्र भवतां समक्षं राष्ट्रीय संस्कृत विद्यापीठस्य मानित विश्वविद्यालयस्य अस्य महामहोपाध्याय इति सम्मानोपाधिना विभूषयितुं योग दर्शन नदीस्नान आचार्यान् अशोक कुमार चट्टोपाध्याय महोदयान् समुपस्थापयामि। योगाचार्यः डॉक्टर अशोक कुमार चट्टोपाध्याय महोदयाः पश्चिमबंग राज्ये 63 अब्दे जनिं प्राप्तवन्तः। इमे श्रीमतां अन्नदाचार्य शास्त्रिणां सुंदरलाल महोदयानां च प्रेरणया श्री सत्य शरण लाहरी महोदयानाम् अन्तेवासित्वे क्रियायोगाभ्यासे नैपुण्यम् अलभन्त। एते कुटुम्बिनोऽपि सन्तः योगिनः अनेकान् शिष्यान् योगविद्यायां समादर्शयन्। एतेषाम् अनेके ग्रन्थाः ओडिया, हिंदी, तेलुगु, तमिल, गुजराती, मराठी, मलयालम, आसाम भाषासु योगीराज श्यामाचरण ग्रंथावली इत्यादयः अनुदिताः क्रियायोगे संपूर्ण भारते युञ्जान योगिनां उपकारकाः सन्ति। समाजस्य क्रियात्मकशीलतायाः प्रतिमूर्तयः इमे UNO संस्थया सम्मानिताः। मान्याः कुलाधिपतयः एवं विधगुरोपेतान् योग दर्शन सार्वभौमान् आचार्यान् अशोक कुमार चट्टोपाध्याय महाभागान् तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठस्य मानित विश्वविद्यालयस्य महामहोपाध्याय इति उपाधिना सभाजयन्तु तत्र भवन्तो भवन्तः इति अनुरुन्धे।
अहं तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन आचार्यान् डॉक्टर अशोक कुमार चटर्जी महोदयान् महामहोपाध्याय इति उपाधिना विभूषयामि। साम्प्रतं वाचस्पति उपाधि प्रदानाय डॉक्टर बनुभाई पटेल महोदयानां समुपस्थापनं विधास्यन्ति आचार्याः के रविशंकर मेनन महोदयाः शिक्षा संकाय प्रमुखाः। Now Dr. Manubhai Patel will be presented to us by Professor K. Ravishankar Menon, Dean Faculty of Education, for the conferment of Vachaspati title. महामहिमशालिनः कुलाधिपति महोदयाः, अहं भवतां तत्र भवतां समक्षं राष्ट्रीय संस्कृत विद्यापीठस्य मानित विश्वविद्यालयस्य अस्य वाचस्पति इति सम्मानोपाधिना विभूषयितुं समाज संस्कृति संचालकान् तत्र भवतः श्री मनुभाई पटेल महोदयान् समुपस्थापयामि। श्री मनुभाई पटेल महोदयाः संस्कृति प्रचारकाः, समग्र गान्धेय मार्ग समन्वयकाः, गुजरात राज्ये बड़ौदा नगरे 20-उत्तरैकविंशतितमे वर्षे प्रादुर्भूवन् विशिष्ट शास्त्री उपाधिं सम्प्राप्य प्राचीन भारतीय संस्कृतेः विषये स्नातकोत्तर उपाधिं लब्धवन्तः। इमे अध्ययन समनन्तरम् आचार्य विनोबा भावे कमलानि सेवमानाः चर्वण्मती कारागारे गतवन्तः। क्विट इंडिया समान्दोलने अपि प्रामुख्यं भागं समागृह्णन्। सीरिया, चाइना, उगांडा, जर्मनी, रशिया देशेषु राष्ट्र प्रातिनिध्यं वहन्तः लोकसभायां अनेकासु समितिषु सभ्यत्वं प्राप्य समाज सेवाम् अकार्षुः। केंद्रीय विद्यालय परिपालन समितेः सदस्यत्वं, बरोडा विश्वविद्यालय प्रतिनिधि समिति अध्यक्षत्वं, एमएस विश्वविद्यालये द्विवारं सदस्यत्वं तैः विभूषिता। साम्प्रतं देहली सरदार पटेल स्मारक समितेः, अहमदाबाद समितेश्च धर्मकर्तृत्वं, गुजरात मोरारजी देसाई नाम्ना प्रथितस्य संस्थानस्य अध्यक्षं, सेवादल अकादमी इत्यस्य आविष्कर्तृत्वं, प्रथमाध्यक्षपदं, अखिल भारतीय सेवादलस्य अध्यक्षं निर्वहन्तः आजीवनं लोकसेवा मंडलस्य प्रातिनिध्यं वहन्ति। मान्याः कुलाधिपतयः सम्प्रार्थयन्ते स्वार्थ भावना विरतान् समाज कल्याणरतान् श्रीमतः मनुभाई पटेल महोदयान् एतान् अस्य राष्ट्रीय संस्कृत विद्यापीठस्य मानित विश्वविद्यालयस्य वाचस्पति इति गौरवोपाधिना सभाजयन्तु अत्र भवन्तु भवन्तः इति। अहं तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन आचार्यान् डॉक्टर मनुभाई पटेल महोदयान् वाचस्पति इति उपाधिना विभूषयामि। वाचस्पति उपाधि प्रदानाय आचार्यान् आदरन् शास्त्र महाभागान् वेद वेदांग संकाय प्रमुखान् अहम् अभिनन्दे तेषां परिचय प्रदानपूर्वकं समुपस्थापयितुम्। The next item will be
the presentation of Dr. M.V. Simhachala Shastri by Professor R.L.N. Shastri, Dean Faculty of Veda Vedantas, for the conferment of Vachaspati title. महामहिमशालिनः राजपति महोदयाः, अहं तत्र भवतां समक्षं राष्ट्रीय संस्कृत विद्यापीठस्य मानिक विश्वविद्यालयस्य वाचस्पतिः सम्मानोपाधिना विभूषयितुं तत्र भवतः श्री मुप्पवरपु वेंकट सिंहाचलशास्त्री महोदया हरिकथा विशारदां समुपस्थापयामि। श्री मुप्पवरपु वेंकट सिंहाचलशास्त्री महोदयाः श्रीमतोः सुब्बम्म केशवराव दम्पत्योः अष्टषष्ट्युत्तरैक द्विविंशे संवत्सरे पुत्ररत्नायमानाः राष्ट्रभाषा प्रवीणाः पुट्टिश्रीरामुलु दिल्लीविश्वविद्यालये आन्ध्रप्रदेश सर्वकारस्य हरिकथा संस्कृति विभागे च प्रशिक्षणम् अवापुः। हरिकथा पितामहस्य श्रीमद् अज्जाड आदिभट्ट नारायणदास वर्यस्य शिष्याणां कलाप्रपूर्णानां श्री करूर रत्नदास भागवतानां श्री सुब्रह्मण्य शास्त्रिणां श्रीमतां बुर्रा शिवरामकृष्ण शर्मणां सान्निध्ये गुरुपरंपरया हरिकथा कलाम् अभ्यस्य श्री वेंकटेश्वर संगीत नृत्य कलाशालायां हरिकथा विभागे उपन्यासकत्वेन कार्यं कुर्वाणाः सन्ति। पंडितप्रवरान् एतान् विभिन्न संस्थाभ्यः हरिकथा सुधानिधिः, हरिकथा चूडामणिः, श्रीरामकथा सुधानिधिः, श्रीरामकथा धाराधरः, हरिकथा कथन सम्राट, हरिकथा गानकलानिधिः, हरिकथा रत्नाकरः, संगीत सेवा निरतः, स्वरझरी इत्यादि बिरुदानि व्यभूषयन्। एते द्विसप्तति मेलकर्तृरागान् शरभनन्दन तालं श्यामशास्त्री कृतिः अद्भुत प्रदर्शन उपन्यासामस्ति विधाय जगद्गुरु शृंगेरी बदरी शंकराचार्याणाम् आसीः परम्परापात्राणि अभूवन्। विभिन्न प्रसार माध्यमेषु धार्मिकोपन्यासान् कुर्वन्तः इमे मलेशिया, सिंगापुर, ब्रिटेन इत्यादि देशेषु प्रख्याताः समाख्यायन्ते। मान्याः कुलाधिपतयः सम्प्रार्थये श्रीमतः मुप्पवरपु वेंकट सिंहाचलशास्त्री महोदयान् एतान् अस्य राष्ट्रीय संस्कृत विद्यापीठस्य मानित विश्वविद्यालयस्य वाचस्पतिः इति गौरवोपाधिना सभाजयन् तत्र भवन्तः इति। तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन आचार्यान् श्री एम.वी. सिंहाचल शास्त्री महोदयान् वाचस्पति इति उपाधिना प्रविष्यामि। तत्र भवतः राधाकांत ठाकुर महाभागान् शैक्षिक संकाय प्रमुखान् विद्यावारिधिपाधि योग्यानां छात्राणां समुपस्थापनाय। Now is the cherishable moment in the lives of the graduates who are to receive their degrees today. I call upon Professor Radhakant Thakur Ji, Dean Academic Affairs, to present the students of Vidya Varadhi for receiving the degrees. के.आर. गुरुमूर्ति निर्देशकः डॉक्टर श्रीनिवास मरखेड़ी। विद्याधर प्रभारा निर्देशकः डॉक्टर आर. चंद्रशेखर। डॉक्टर नवीन कुमार मिश्रा। नवीन कुमार मिश्रा निर्देशिका भवति डॉक्टर एन. लता। अशोक कुमार सतपथी निर्देशिका डॉक्टर सत्यनारायण आचार्य महोदय। पद्मजा निर्देशिका भवति प्रोफेसर के. रविशंकर मेनन जी महोदय। गोपाल कृष्ण हेगड़े निर्देशकः डॉक्टर ए. श्रीपाद भट्ट जी। केरी वेंकटनाथन निर्देशकः प्रोफेसर केरी एकनाथन।
भट्ट निर्देशकः श्री रंगनाथन जी महोदय वी पवन कुमार निर्देशकः डॉक्टर वी.एस. विष्णु भट्टाचार्य तिरुमल निर्देशकः प्रोफेसर जे रामकृष्ण एस गायत्री निर्देशकः R.N. शास्त्री एस गायत्री निर्देशकः प्रोफेसर R.N. नरसिंह शास्त्री नारायण वैद्य सुब्रायन टेडी जी महोदय निर्देशकः ए गिरिजा निर्देशकः प्रोफेसर एस सुदर्शन शर्मा जी महोदय मंजुनाथ भट्ट निर्देशकः प्रोफेसर के.ई. देवनाथन जी महोदय ईवी सुब्रमण्यम शास्त्री निर्देशकः प्रोफेसर जी.एस.आर. कृष्णमूर्ति ई. गणेश कुमार निर्देशकः प्रोफेसर के. राम सूर्यनारायण जी महोदय जी. नरसिंहलू निर्देशकः डॉक्टर के. गणपति भट्ट जी महोदय विष्णुपति गिरी निर्देशकः प्रोफेसर राधाकांत ठाकुर श्रीनिवास पंडा निर्देशकः प्रोफेसर राधाकांत ठाकुर सौजन्य गोविंद बिरला निर्देशकों R.N. शास्त्री जी महोदय जी.एस.आर. कृष्णमूर्ति जी महोदय रवैया स्वामी निर्देशकः डॉक्टर के. गणपति जी महोदय तपन कुमार गढ़ निर्देशकः डॉक्टर पुरंदर रेड्डी जी महोदय विघ्नेश्वर मिश्रा R.S. सिम्हा निर्देशकः मुरलीधर शर्मा जी महोदय नारायण दत्त सुवेदी निर्देशकः डॉक्टर सत्यनारायण आचार्य जी महोदय एम प्रफुल्ल निर्देशकः प्रोफेसर के. राम सूर्यनारायण जी महोदय वाय श्रीनिवास शर्मा निर्देशकः प्रोफेसर जी.एस.आर. कृष्णमूर्ति जी महोदय वी. सुषमा निर्देशकों प्रोफेसर O.S. रामलाल शर्मा जी महोदय डॉक्टर श्रीनिवास वरखेड़ी जी महोदय अंतिमः सनत कुमार त्रिपाठी निर्देशिका डॉक्टर के. कादम्बिनी इदिलो पोटा नल्लो नल्लदांडा तस्मिन्नेव क्रमे एम्फिल् छात्राणाम् उपस्थापनाय तत्र भवतः आचार्यान् R.N. शास्त्री महोदयान् अहम् अनुरोधे तान् उपस्थापयितुम्। Now the degrees of MPhil comprising all Shastras will be given by Professor R.N. Shastri, Dean Faculty of Veda Vedanta. माननीय कुलाधिपतयः
एम्फिल् स्नातकाः उत्तिष्ठन्तु एम्फिल् स्नातकाः उत्तिष्ठन्तु माननीयः कुलाधिपतयः अहं भवतां समक्षं नवपञ्चाशत्सङ्ख्याकान् एम्फिल् स्नातकान् उपस्थापयामि एतैः यथाविधि व्याकरण ज्योतिष न्याय वेदान्त साहित्य शिक्षाशास्त्रादि विषयेषु परीक्षाद्वारा आत्मनः एम्फिल् इत्युपाधेः योग्यता सम्पादिता प्रार्थये The degree holders of Shiksha Shastri will be presented by Professor K. Ravishankar Menon ji. शिक्षा शास्त्र छात्राः उत्तिष्ठन्तु माननीयाः कुलाधिपतयः अहं भवतां समक्षं 49 संख्यकान् शिक्षाशास्त्र स्नातकान् उपस्थापयामि एतैः शिक्षाशास्त्र परीक्षायां निर्धारितान् विषयान् सम्यक् अधीत्य परीक्षाद्वारा आत्मनः शिक्षाशास्त्रोपाधेः योग्यता सम्पादिता प्रार्थये एतान् शिक्षाशास्त्रोपाधिप्रदानेन सभाजयन्तु अत्र भवन्तु भवन्तः इति अहं तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन शिक्षाशास्त्री इति उपाधये भवतः अनुमन्ये अनुरुद्धे च भवन्तः आजीवनम् अस्य उपाधेः योग्यतां संवर्धयेयुः इति शिक्षाशास्त्र स्नातकाः उपविशन्तु साम्प्रतं स्वर्णपदकभाजां छात्राणाम् उपस्थापनं विधास्यन्ति कुलसचिवाः आचार्य रविशंकर मेनन महोदयाः। I request Professor K. Ravishankar Menon, Dean Faculty of Shiksha Shastra, to present the gold medalists and other prize winners. माननीयाः कुलाधिपतयः अहं भवतां समक्षं 20 स्वर्णपदक पुरस्कारभाजः स्नातकान् उपस्थापयामि प्रार्थये एतान् पुरस्कारप्रदानेन सभाजयन्तु अत्र भवन्तु भवन्तः इति अहं तिरुपति राष्ट्रीय संस्कृत विश्वविद्यालयस्य कुलाधिपतित्वेन स्वर्णपदकादि पुरस्कारार्थं भवतः अनुमन्ये स्वप्ना बसेठी कुलाधिपति स्वर्णपदक साहित्याचार्य SD रघुनाथाचार्य स्वर्णपदक Thank you, sir, Honorable Justice, sir, for the thought-provoking speech and enlightening the graduates with a rich knowledge in Sanskrit literature. If you don't mind, Now, my humble request to Professor Prajnana Vachaspati J.B. Patnaik ji to address the gathering. Oh, Baba, but why did Baba get सामने की रखें करें ना बाकी जगदानंद कंदाय प्रणतार्तिहराय च from Kolkata to Hyderabad, one day in Hyderabad, जगन्नाथाय ते नमः Hyderabad to Tirupati. सर्वदुःख विनाशाय सर्वदेवमयाय च Otherwise, direct. शेषाचल निवासाय श्रीनिवासाय ते नमः I would have. Justice Dr. Mukundagam Sharma, Chief Guest of the Convocation, Mrs. Sharma, Professor Harikrishna Satpathy, Vice Chancellor, members of the Board of Management and Academic Council, members of the teaching and non-teaching staff, distinguished guests to be felicitated, already felicitated, invitees, members of the press, my dear Snatakas, students and friends. It is a great pleasure and privilege for me to preside over the 16th convocation of the Rashtriya Sanskrit Vidyapitha. Altogether, 95 students have received their Shastri degrees. 235 students have been awarded PG Acharya degrees. 59 students and 50 scholars have been conferred with Vishistacharya, MPhil and Vidya Bharati PhD degree. I congratulate them and wish them a bright future. On this occasion, two distinguished Sanskrit scholars, Dr. Samudrala Lakshmanaya and Dr. Ashok Kumar Chatterjee, have been conferred with Mahamopadhyaya titles, and two eminent persons, Dr. Manubhai Patel and Sri M.B. Singachal Sastri,
who have distinguished themselves in the field of social service have been conferred with the title of Vidya Vachaspati honorary degree. The university feels proud to honor them. I congratulate them for their distinguished service to the country. I may mention here that Sri Manubhai Patel is the president of the People's Society. You must know the history of the People's Society. The People's Society was founded by Lala Lajpat Rai, the famous freedom fighter. And at one time it was headed by Sri Lal Bahadur Shastri, who was the former Prime Minister of India. We are lucky to have Honorable Justice Dr. Mukundakam Sharma, former Judge of the Supreme Court of India and Chancellor of Sri Lal Bahadur Shastri Rashtriya Sanskrit Vidyapita, New Delhi, for having agreed to be here to deliver the convocation address. He hails from a distinguished family of Sanskrit scholars and he is a well-known lover of Sanskrit himself. I thank him for accepting our invitation and congratulate him for his appointment as Chancellor of Sri Lal Bahadur Shastri Rashtriya Sanskrit Vidyapita. It is pleasing to know that the enrollment in the university is growing every year. Currently, the university has 1,600 students on its rolls, and the male-female ratio of the students is 60-40, which is good for a Sanskrit university. I hope the time will come very soon when there will be complete parity of male-female students. Empowering of women is the prime need of the hour, and women's education in the past was much neglected. Only through female power, the much needed change in our social outlook can be achieved, and the country's progress will be much faster than it is today. It is a matter of great satisfaction that our university has been chosen as the center of excellence for traditional shastras by the University Grants Commission. There has been spectacular progress during the current academic session. Some new additional buildings have been constructed. Extra central facilities for the inmates of the university have been created, and many new innovative courses and academic programs have been introduced. I deeply appreciate the efforts of the Vice Chancellor, Professor Harikrishna Satpathy, and his able team of committed teachers and non-teaching staff. This has been a trend in the last so many years, and I hope it will continue with renewed vigor. I am the Chancellor of a number of universities in Assam by virtue of my appointment as the Governor of the state. But I consider the Chancellorship of this university as a unique one because of my great love for Sanskrit. There was a time when Sanskrit education was neglected in this country, the country of its origin. But the situation is fast changing, and Sanskrit, I am sure, would regain its honored place. A time would come, the situation would be so created that every Indian child would learn Sanskrit, and there would be no necessity for demanding Sanskrit to be a compulsory subject at the secondary level. People are yet to understand that in ancient times, Sanskrit was the international medium of learning. Mathematics and physics, chemistry and medicine, metallurgy and architecture, along with history and literature, philosophy and religion. India was considered to be the hub of knowledge. Asmadesha prasutasya sakasad agrajanmana swam swam saritram sikhiran prithibhyam sarvamahava. There were many great scientific discoveries and technological advancement. A great Buddhist philosopher, Nagarjuna, who belonged to the state of Andhra Pradesh, was also a great scientist, who said, I would make this world free from poverty through the application of science. Siddhe rasa karishyami vidyaridra vidam jagat. India was the first country which discovered zero and made significant advances in mathematical sciences and astrology. We had great names like Baraham Mihira,
and his daughter Belavati. Brahmagupta, who had declared that sun was still and the earth was moving around it, centuries before Galileo. Bhaskaracharyas 1 and 2 were known for their work in astronomy. In medicine, there was Sushruta, a great surgeon who lived 2500 years ago and was said to have used 500 different instruments and accomplished miracles in plastic surgery. The world famous universities of Nalanda, Takshashila, Pushpagiri, etc. attracted students from all over the world. However, for a pretty long time, the society became static and India lost the art of innovation and self-renewal. Then came the Industrial Revolution in the West and consequent development in modern science and technology, resulting in the Western domination of the world for more than 200 years. Today, hundreds of thousands of Indian students are leaving the country for better education to universities abroad. Can we build excellent universities to reverse this trend? We can. We are now a dynamic society, a state determined to achieve the maximum growth. We have got an enormous youth power, which few countries have. We have resources and we can achieve anything that we sincerely desire. The university is not just an institution to issue degrees and doctorate certificates. It must be a storehouse of knowledge, disseminating knowledge to all seekers coming under the portals. It must produce excellent teachers in order to educate the masses living outside, particularly the illiterate and the half-illiterate in our society today. We have served IIT. We have several IITs, 500 universities, and many famous central institutes of research and development. But the ranking, however, of our universities in the world is still deplorable. According to Times Higher Education Supplement, our IIT is ranked 50 in the world, IIMS 84, and the famous JNU no place in 192, under 200. China is far ahead of us. The Beijing University is ranking 15 in the world. Friends, you have been trained in one of the best universities which teaches you ancient literature and modern knowledge. Sanskrit literature is the oldest literature of the world that contains the most valuable treasures related to human life and livelihood. It scorns narrowness of mind and emphasizes on developing a world outlook. Udara Saritanantu Vasudhaiva Kutumbakam. It teaches us to pray for peace for the entire universe. Om Dev Shanti, Antariksham Shanti, Prithvi Shanti, Apa Shanti, Osadaya Shanti, Vanaspataya Shanti, Vishwadeva Shanti, Brahma Shanti, Shanti Reva Shanti, Sama Shanti Revu, Om Shanti, Shanti, Shanti. This is the Vedic mantra which accompanies every religious ritual of a Hindu. Friends, learning is a lifelong process. Ananta Sahasram Bhavavastha Vigna Sarpascha Kala Bahuveditabhyam. Knowledge empowers a person. Jnanameva Shakti. Let us have an open mind and relentless quest for knowledge. Please remember that you are the proud citizens of a great country that played the role of Guru for the entire world at one point of time. As you know, we are now celebrating the 150th birth anniversary of Swami Vivekananda, who could conceptualize an education that ensured the development of a complete personality of all individuals. While defining education, he told, education is the manifestation of perfection already in man. He further observed, we want that education by which
the character is formed, confidence is created, and by which we can stand on our own legs. Be self-confident and live an honest life. With these words, I conclude and pray, Bhagavan Sri Venkatesha Bhavatam Sarvesham Mangalam Sukusalam Vidodhatu Shivastu Kubanta. साम्प्रतं कार्यक्रमो भवति अधैव अध्यक्षवर्यैः उद्घोषितम् अस्मिन् वर्षे स्वामी विवेकानन्द सार्धशतैकतम जयन्ती उत्सवः प्रचलति। तदर्थम् अस्माकं विद्यापीठपक्षतः कुलपतीनाम् आदेशेन शीर्षि इति एका पत्रिका चलति। सा पत्रिका विशेषसञ्चिकारूपेण अस्माभिः प्रकाशिता वर्तते। तस्याः उन्मोचनं कुर्वन्ति अस्माकं मान्याः कुलाधिपतयः। I request Honorable Chancellor Dr. J.B. Patnaik ji to release Saimusi special issue and a CD on songs on Swami Vivekananda. Everyone is aware of the fact that this year we are celebrating the 150th birth anniversary of Swami Vivekananda. The songs in the CD कार्यक्रमस्य समापनघोषणं विधास्यन्ति अस्माकं महामहिमशालिनः कुलाधिपतिमहोदयाः। तान् अहं प्रार्थये उद्घोषणाय। I request the Honorable Chancellor to declare the convocation closed. अहं तिरुपति राष्ट्रीय संस्कृत विद्यालयस्य विश्वविद्यालयस्य कुलाधिपतित्वेन दीक्षान्त समारोहस्य समाप्तिम् उद्घोषयामि। अधुना राष्ट्रगानं सर्वे उत्तिष्ठन्तु। तदनन्तरम् अतिथयः गमिष्यन्ति। तत्पश्चात् वयं गच्छामः। Please stand until the national anthem ends, and also please wait till the procession of the honorary guest leaves. Thank you one and all. Please wait till the procession leaves.